कर्णाभ्यां नमः। मानस्तोके तनये मानायुषमानो गोष्मानो शरीरः वीरान् मानो रुद्रभावजोगधीरहविष्मन्दो नमसा विदेवते। नासिकाभ्यां नमः। अवदत्यजनस्मकं सहस्रात् कृते दीर्घसंज्ञानां भव नमः। ीनग्रीवाशिगन्धाः सर्वाप्राप्तमाजराः एकाकुन्दहस्ययोजने पुनर्वाणिसंवसि कण्ठाय नमः। नीलग्रीवाशिगन्धायमकं रुद्रापश्याः एकाकुन्दहस्ययोजने पुनर्वाणिसंवसि उपकण्ठाय नमः। नमस्ते अस्मायुधायानाधाय भक्तवे उपाभ्यामते नमो बाहुभ्यां बाहुभ्यां नमः। यादेः दुर्मीदुष्टमहस्ते भूपदे धनुः तयास्मानुषस्तमयक्ष्मया परिभुज बाहुभ्यां नमः। हरिणोरुद्रस्य हेतुर्णकुमेत्यमदिरगायोः नमः। एते यत्थानिदरन्तिकाबन्धोनिषिङ्गिनः तेषां सहस्रयोजने वदन्वानुदन्ति हस्ताभ्यां नमः। सत्यो जातं प्रपद्यां सत्यो जाताय वै नमो नमः। अवोद्भवाय नमः। पुष्टाभ्यां नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः प्राणाय नमः कलविकरणाय नमो बलाय नमो बलप्रभनाय नमः सर्वभूतरमणाय नमो मनोरमणाय नमः। तर्जनीभ्यां नमः। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते। मध्यमाभ्यां नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः।